जद्दारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्षं भवजलतरणिः सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनिमित्तं श्रीपतिर्वैष्णवानां शैवानां भैरवाक्ष्यं पशुपतिरिति जासाक्ततत्त्वो च शक्तिः बौद्धानां बुद्धरूपं ऋषभजतिवरं जैनसिद्धान्तसारं शादेवं पातु नित्यं कलिकुलगुहरं श्रीनीलशैलाधिनाथं पंचदशाध्यायः श्रीपुरुषोत्तमो योग श्रीभगवानुवाच ऊर्ध्वो मूलमध्यशाखमस्वस्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अथश्वरधो प्रसुतां तस्य शाखां गुणः प्रवृद्धां विषयो प्रवाळः अथस्य मूलाः ननुशन्ततानि कर्मानुबन्धीनि मनुष्यलोके रूपमस्येह ततोपलभ्यते नम्तो न चार्दी न च सम्प्रतिष्ठा स्वस्थमेनं सविरूढमूलं मसङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत् परिमार्गितव्यं यस्मिन् गतानो नृवतन्ति भूयः।